ॐ चं चामुण्डे ह्रां ह्रीं ह्रूं चरममुण्डे शबनबनहिते भीषणे भीमवक्त्रे क्रां क्रीं क्रूं क्रोधमूर्तिभिः कृतस्तव मुखे रौद्रदंष्ट्राकराले कं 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 कालरात्रे भ्रमसि जगदिदं भक्षयन्ति ग्रसन्ति हुङ्कारोच्चारयन्ति प्रददुर्दुरितं चण्डमुण्डा प्रचण्डा ह्रां ह्रीं ह्रूं रुद्रमूर्ते त्रिभुवननमिते पाशहस्ते त्रिनेत्रे ह्रां ह्रीं ह्रूं रङ्गे रङ्गे किलिकिलितरते शूलहस्ते प्रचण्डे लां लीं लुं लम्भजिह्वे हसति कहलका शुद्धघोराट्टहासे कङ्काले कालरात्रे प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा घ्रां घ्रीं घ्रूं घोररूपे घगघगघरजिटिते रारवरावघोरे निर्मासिं शुष्कजङ्घे पिबतु नवरसा धूम्रधूम्रायमाने द्रां द्रीं द्रुं द्रावयन्ते सकलभुवि तथा यक्षगन्धर्वनागेः क्षां क्षीं क्षुं क्षोभयन्ते प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा भ्रां ह्रीं ह्रूं चण्डवक्रे हरिहरनिमिते रुद्रमूर्तिष्टकीर्ते चन्द्रादित्यौ च कर्णो जटमुकुटशिरो वेष्टितां केतुमालां स्त्रक्वासौ चोरगेन्द्रा शशिकिरणनिभा तारकोहारकण्ठे सा देवी दिव्यमूर्ति प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा खं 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 गवस्ते वरकरणनिभे सूर्यकान्ते स्वतेजा विद्युज्ज्वालावलीनां नवशति महाकृत्तिका दक्षिणेन वामहस्ते कपालं वरविमलसुरा पूरितं धारयन्ते देवी दिव्यमूर्ते प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा हुं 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 हुङ्काररात्रे पुरुषतमथनी धूम्रमारी कुमारी ह्रां ह्रीं ह्रूं हत्तिशोरा खिलकिलिकला शब्द अट्टहासे हां हां भू प्रभूते किलिकिलितमुखा कीलयन्ते ग्रसन्ते हुङ्कारोच्चारयन्ते प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा भृङ्गे काले कपालिनी परिजनसहिते चण्डचामुण्डनित्या रौं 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 रौङ्कारनित्ये शशिकरधवले कालकूटे दुरन्ते हुं हुं हुङ्कारिणी सुरगणनिमिते कालकाले विकारे त्रैलोक्यं वश्यकारे प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा वन्दे चण्डप्रचण्डा डमरुमणिमारणोष्टाचकारघण्टे नृत्यान्ते याट्टपाते रटपटविभ्रे निर्मला मन्त्रमाला शुष्के कुक्षे वहन्ते खरि सखा चर्चनी प्रेतमाला उच्चे श्वेताट्टहासे घरु तरता त्वं चण्डमुण्डा प्रचण्डा त्वं ब्राह्मी त्वं रौद्री त्वं च शुकगमना त्वं च देवी कुमारी त्वं चक्रे चक्रहस्ता घर घर तरता त्वं वराहस्वरूपा रौद्रे त्वं चर्ममुण्डा सकलभुवितले संस्थिते स्वर्गमार्गे पाताले शैलशृङ्गे हरिहरिनमिते देवी चण्डे नमस्ते। रक्षत्वं मुण्डधारे गिरिगुहविहिरे निर्झरे पर्वते वा संग्रामे शत्रुमध्ये शशिवरभविते संकटे कुत्सिते वा व्याघ्रे चौरे च सर्वेभ्यो दधिभुवितले तथा वह्निमध्यदुर्गे रक्षे त्वां दिव्यमूर्ति प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। इत्येवं बीजमन्त्रे स्तवनमितं शिवं पातकं व्याधिनाशं प्रत्यक्षं दिव्यरूपं ग्रहणमथनं मर्दनं शाकिनाकम्। इत्येवं वेगवेगं सकलभयहरं मन्त्रमूर्तिश्च नित्यं मन्त्राणां स्तोत्रं यः पठति लभतो प्रार्थितां मन्त्रसिद्धं प्रार्थिनां मन्त्रसिद्धम्। ॐ नमः इति। ॐ चं चामुण्डे ह्रां ह्रीं ह्रूं चरममुण्डे शबनबनहिते भीषणे भीमवक्त्रे क्रां क्रीं क्रूं क्रोधमूर्तिभिः कृतस्तव मुखे रौद्रदंष्ट्राकराले कं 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 कालरात्रे भ्रमसि जगदिदं भक्षयन्ति ग्रसन्ति हुङ्कारोच्चारयन्ति प्रददुर्दुरितं चण्डमुण्डा प्रचण्डा ह्रां ह्रीं ह्रूं रुद्रमूर्ते त्रिभुवननमिते पाशहस्ते त्रिनेत्रे ह्रां ह्रीं ह्रूं रङ्गे रङ्गे किलिकिलितरते शूलहस्ते प्रचण्डे लां लीं लुं लम्भजिह्वे हसति कहलका शुद्धघोराट्टहासे कङ्काले कालरात्रे प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा घ्रां ह्रीं ह्रूं घोररूपे घगघगघरजिटिदे रारवरावघोरे निर्मासिं शुष्कजङ्घे पिबतु नवरसा धूम्रधूम्रायमाने द्रां द्रीं द्रुं द्रावयन्ते सकलभुवि तथा यक्षगन्धर्वनागेः क्षां क्षीं क्षुं क्षोभयन्ते प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा भ्रां ह्रीं ह्रूं चण्डवक्रे हरिहरनिमिते रुद्रमूर्तिश्च कीर्ति चन्द्रादित्यौ च कर्णो जटमुकुटशिरो वेष्टितां केतुमालां स्त्रक्वासौ चोरगेन्द्रा शशिकिरणनिभा तारकोहारकण्ठे सा देवी दिव्यमूर्ति प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा खं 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 गवस्ते वरकरणनिभे सूर्यकान्ते स्वतेजा विद्युज्ज्वालावलीनां नवशतिमहा कृत्तिका दक्षिणेन वामहस्ते कपालं वरविमलसुरा पूरितं धारयन्ते देवी दिव्यमूर्ते प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा हुं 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 हुङ्काररात्रे पुरुषतमथिनी धूम्रमारी कुमारी ह्रां ह्रीं ह्रूं हत्तिशोरा खिलकिलिकला शब्द अट्टहासे हां हां भू प्रभूते किलिकिलितमुखा कीलयन्ते ग्रसन्ते हुङ्कारोच्चारयन्ते प्रदहत दुरितं चण्डमुण्डा प्रचण्डा भृङ्गे काले कपालिनी परिजनसहिते चण्डचामुण्डनित्या रौं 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 रौङ्कारनित्ये शशिकरधवले कालकूटे दुरन्ते हुं हुं हुङ्कारिणी सुरगणनिमिते कालकाले विकारे त्रैलोक्यं वश्यकारे प्रदहत दुरितं चण्डमुण्डा प्रचण्डा वन्दे चण्डप्रचण्डा डमरुमणिमारणोष्टाचकारघण्टे नृत्यान्ते याट्टपाते रटपटविभ्रे निर्मला मन्त्रमाला शुष्के कुक्षे वहन्ते खरि खरि सखा चर्चनी प्रेतमाला उच्चे शैत्याट्टहासे घरु घरु तरता त्वं चण्डमुण्डा प्रचण्डा त्वं ब्राह्मी त्वं रौद्री त्वं च शुकगमना त्वं च देवी कुमारी त्वं चक्रे चक्रहस्ता घर घर तरता त्वं वराहा स्वरूपा रौद्रे त्वं चर्ममुण्डा सकलभुवितले संस्थिते स्वर्गमार्गे पाताले शैलशृङ्गे हरिहरिनमिते देवी चण्डे नमस्ते। रक्षत्वं मुण्डधारे गिरिगुहविहिरे निर्झरे पर्वते वा संग्रामे शत्रुमध्ये शशिवरभविते संकटे कुत्सिते वा व्याघ्रे चौरे च सर्वेभ्यो दधिभुवितले तथा वह्निमध्यदुर्गे। रक्षेत्वां दिव्यमूर्ति प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। इत्येवं बीजमन्त्रे स्तवनमितं शिवं पातकं व्याधिनाशं प्रत्यक्षं दिव्यरूपं ग्रहणमथनं मर्दनं शाकिनाकम्। इत्येवं वेगवेगं सकलभयहरं मन्त्रमूर्तिश्च नित्यं मन्त्राणां स्तोत्रं यः पठति लभतो प्रार्थितां मन्त्रसिद्धं प्रार्थिनां मन्त्रसिद्धं। ॐ नमः इति। ॐ चं चामुण्डे रां ह्रीं ह्रूं चरममुण्डे शबनवनहिते भीषणे भीमवक्त्रे क्रां क्रीं क्रूं क्रोधमूर्तिभिः कृतस्तवमुखे रौद्रदंष्ट्राकराले कं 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 कालरात्रे भ्रमसि जगदिदं भक्षयन्ति ग्रसन्ति हुङ्कारोच्चारयन्ति प्रददुदुरितं चण्डमुण्डा प्रचण्डा। ह्रां ह्रीं ह्रूं रुद्रमूर्ते त्रिभुवननमिते पाशहस्ते त्रिनेत्रे ह्रां ह्रीं ह्रूं रङ्गे रङ्गे किलिकिलितरते शूलहस्ते प्रचण्डे लां लीं लुं लम्भजिह्वे हसति कहलका शुद्धघोराट्टहासे कङ्काले कालरात्रे प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। घ्रां घ्रीं घ्रूं घोररूपे घगघगघरजिटिते रारवरावघोरे निर्मासिं शुष्कजङ्घे पिबतु नवरसा धूम्रधूम्राजमाने द्रां द्रीं द्रुं द्रावयन्ते सकलभुवि तथा यक्षगन्धर्वनागेः क्षां क्षीं क्षुं क्षोभयन्ते प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। भ्रां ह्रीं ह्रूं चण्डवक्रे हरिहरनिमिते रुद्रमूर्तिश्च कीर्ति चन्द्रादित्यौ च कर्णौ जटमुकुटशिरो वेष्टितां केतुमालां स्त्रक्वासौ चोरगेन्द्रा शशिकिरणनिभा तारकोहारकण्ठे सा देवी दिव्यमूर्ति प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। खं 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 गवस्ते वरकरणनिभे सूर्यकान्ति स्वतेजा विद्युज्ज्वालावलीनां नवशति महाकृत्तिका दक्षिणेन वामहस्ते कपालं वरविमलसुरा पूरितं धारयन्ते देवी दिव्यमूर्ते प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। हुं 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 हुङ्काररात्रे पुरुषतमथनी धूम्रमारी कुमारी ह्रां ह्रीं ह्रूं हत्तिशोरा खिलकिलिकला शब्द अट्टहासे हां हां भू प्रभूते किलिकिलितमुखा कीलयन्ते ग्रसन्ते हुङ्कारोच्चारयन्ते प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। भृङ्गे काले कपालिनी परिजनसहिते चण्डचामुण्डनित्या रौं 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 रौङ्कारनित्ये शशिकरधवले कालकूटे दुरन्ते हुं हुं हुङ्कारिणी सुरगणनिमिते कालकाले विकारे त्रैलोक्यं वश्यकारे प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। वन्दे चण्डप्रचण्डा डमरुमणिमारणोष्टाचकारघण्टे नृत्यान्ते याट्टपाते रटपटविभ्रे निर्मला मन्त्रमाला शुष्के कुक्षे वहन्ते खरि खरि सखा चर्चनी प्रेतमाला उच्चे शैत्याट्टहासे घरु घरु तरता त्वं चण्डमुण्डा प्रचण्डा। त्वं ब्राह्मी त्वं रौद्री त्वं च शुकगमना त्वं च देवी कुमारी त्वं चक्रे चक्रहस्ता घर घर तरता त्वं वराहा स्वरूपा रौद्रे त्वं चर्ममुण्डा सकलभुवितले संस्थिते स्वर्गमार्गे पाताले शैलशृङ्गे हरिहरिनमिते देवी चण्डे नमस्ते। रक्षत्वं मुण्डधारे गिरिगुहविहिरे निर्झरे पर्वते वा संग्रामे शत्रुमध्ये शशिवरभविते संकटे कुत्सिते वा व्याघ्रे चौरे च सर्वेभ्यो दधिभुवितले तथा वह्निमध्यदुर्गे रक्षे त्वां दिव्यमूर्ति प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। इत्येवं बीजमन्त्रे स्तवनमितं शिवं पातकं व्याधिनाशं प्रत्यक्षं दिव्यरूपं ग्रहणमथनं मर्दनं शाकिनाकम् इत्येवं वेगवेगं सकलभयहरं मन्त्रमूर्तिश्च नित्यं मन्त्राणां स्तोत्रं यः पठति लभतो प्रार्थितां मन्त्रसिद्धं प्रार्थिनां मन्त्रसिद्धम्। ॐ नमः इति। ॐ चं चामुण्डे रां ह्रीं ह्रूं चरममुण्डे शबनवनहिते भीषणे भीमवक्त्रे क्रां क्रीं क्रूं क्रोधमूर्तिभिः कृतस्तवमुखे रौद्रदंष्ट्राकराले कं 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 कालरात्रे भ्रमसि जगदिदं भक्षयन्ति ग्रसन्ति हुङ्कारोच्चारयन्ति प्रददुदुरितं चण्डमुण्डा प्रचण्डा। ह्रां ह्रीं ह्रूं रुद्रमूर्ते त्रिभुवननमिते पाशहस्ते त्रिनेत्रे ह्रां ह्रीं ह्रूं रङ्गे रङ्गे किलिकिलितरते शूलहस्ते प्रचण्डे लां लीं लुं लम्भजिह्वे हसति कहलका शुद्धघोराट्टहासे कङ्काले कालरात्रे प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। घ्रां घ्रीं घ्रूं घोररूपे घगघगघरजिटिते रारवरावघोरे निर्मासिं शुष्कजङ्घे पिबतु नवरसा धूम्रधूम्रायमाने द्रां द्रीं द्रुं द्रावयन्ते सकलभुवि तथा यक्षगन्धर्वनागेः क्षां क्षीं क्षुं क्षोभयन्ते प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। भ्रां ह्रीं ह्रूं चण्डवक्रे हरिहरनिमिते रुद्रमूर्तिश्च कीर्ते चन्द्रादित्यौ च कर्णो जटमुकुटशिरो वेष्टितां केतुमालां स्त्रक्वासौ चोरगेन्द्रा शशिकिरणनिभा तारकोहारकण्ठे सा देवी दिव्यमूर्ति प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। खं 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 गवस्ते वरकरणनिभे सूर्यकान्ते स्वतेजा विद्युज्ज्वालावलीनां नवशति महाकृत्तिका दक्षिणेन वामहस्ते कपालं वरविमलसुरा पूरितं धारयन्ते देवी दिव्यमूर्ते प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। हुं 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 हुङ्काररात्रे पुरुषतमथनी धूम्रमारे कुमारे ह्रां ह्रीं ह्रूं हत्तिशोरा खिलकिलिकला शब्द अट्टहासे हां हां भूप्रभूते किलिकिलितमुखा कीलयन्ते ग्रसन्ते हुङ्कारोच्चारयन्ते प्रदहत दुरितं चण्डमुण्डा प्रचण्डा। भृङ्गे काले कपालिनी परिजनसहिते चण्डचामुण्डनित्या रौं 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 रौङ्कारनित्ये शशिकरधवले कालकूटे दुरन्ते हुं हुं हुङ्कारिणी सुरगणनिमिते कालकाले विकारे त्रैलोक्यं वश्यकारे प्रदहत दुरितं चण्डमुण्डा प्रचण्डा। वन्दे चण्डप्रचण्डा डमरुमणिमारणोष्टाचकारघण्टे नृत्यान्ते याट्टपाते रटपटविभ्रे निर्मला मन्त्रमाला शुष्के कुक्षे वहन्ते खरि खरि सखा चर्चनी प्रेतमाला उच्चे शैत्याट्टहासे घरु घरु तरता त्वं चण्डमुण्डा प्रचण्डा। त्वं ब्राह्मी त्वं रौद्री त्वं च शुकगमना त्वं च देवी कुमारी त्वं चक्रे। चक्रहस्ता घर्घरितरता त्वं वराहस्वरूपा रौद्रे त्वं चर्ममुण्डा सकलभुवितले संस्थिते स्वर्गमार्गे पाताले शैलशृङ्गे हरिहरिनमिते देवी चण्डे नमस्ते। रक्षत्वं मुण्डधारे गिरिगुहविहिरे निर्झरे पर्वते वा संग्रामे शत्रुमध्ये शशिवरभविते संकटे कुत्सिते वा व्याघ्रे चौरे च सर्वेभ्यो दधिभुवितले तथा वह्निमध्यदुर्गे रक्षे त्वां दिव्यमूर्ति प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। इत्येवं बीजमन्त्रे स्तवनमितं शिवं पातकं व्याधिनाशं प्रत्यक्षं दिव्यरूपं ग्रहणमथनं मर्दनं शाकिनाकम् इत्येवं वेगवेगं सकलभयहरं मन्त्रमूर्तिश्च नित्यं मन्त्राणां स्तोत्रं यः पठति लभतो प्रार्थितां मन्त्रसिद्धं प्रार्थिनां मन्त्रसिद्धम्। ॐ नमः इति। ॐ चं चामुण्डे ह्रां ह्रीं ह्रूं चरममुण्डे शबनबनहिते भीषणे भीमवक्त्रे क्रां क्रीं क्रूं क्रोधमूर्तिभिः कृतस्तव मुखे रौद्रदंष्ट्राकराले कं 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 कालरात्रे भ्रमसि जगदिदं भक्षयन्ति ग्रसन्ति हुङ्कारोच्चारयन्ति प्रददुर्दुरितं चण्डमुण्डा प्रचण्डा। ह्रां ह्रीं ह्रूं रुद्रमूर्ते त्रिभुवननमिते पाशहस्ते त्रिनेत्रे ह्रां ह्रीं ह्रूं रङ्गे रङ्गे किलिकिलितरते शूलहस्ते प्रचण्डे लां लीं लुं लम्भजिह्वे हसति कहलका शुद्धघोराट्टहासे कङ्काले कालरात्रे प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। घ्रां घ्रीं घ्रूं घोररूपे घगघगघरजिटिते रारवरावघोरे निर्मासिं शुष्कजङ्घे पिबतु नवरसा धूम्रधूम्रायमाने द्रां द्रीं द्रुं द्रावयन्ते सकलभुवि तथा यक्षगन्धर्वनागेः क्षां क्षीं क्षुं क्षोभयन्ते प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। भ्रां ह्रीं ह्रूं चण्डवक्रे हरिहरनिमिते रुद्रमूर्तिश्च कीर्ति चन्द्रादित्यौ च कर्णौ जटमुकुटशिरो वेष्टितां केतुमालां स्त्रक्वासौ चोरगेन्द्रा शशिकिरणनिभा तारकोहारकण्ठे सा देवी दिव्यमूर्ति प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। खं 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 गवस्ते वरकणनिभे सूर्यकान्ते स्वतेजा विद्युज्ज्वालावलीनां नवशतिमहा कृत्तिका दक्षिणेन वामहस्ते कपालं वरविमलसुरा पूरितं धारयन्ते देवी दिव्यमूर्ते प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। हुं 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 हुङ्काररात्रे पुरुषतमथनी धूम्रमारी कुमारी ह्रां ह्रीं ह्रूं हत्तिशोरा खिलकिलिकला शब्द अट्टहासे हां हां भू प्रभूते किलिकिलितमुखा कीलयन्ते ग्रसन्ते हुङ्कारोच्चारयन्ते प्रदहत दुरितं चण्डमुण्डा प्रचण्डा। भृङ्गे काले कपालिनी परिजनसहिते चण्डचामुण्डनित्या रौं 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 रौङ्कारनित्ये शशिकरधवले कालकूटे दुरन्ते हुं हुं हुङ्कारिणी सुरगणनिमिते कालकाले विकारे त्रैलोक्यं वश्यकारे प्रदहत दुरितं चण्डमुण्डा प्रचण्डा। वन्दे चण्ड प्रचण्डा डमरुमणिमारणोष्टाचकारघण्टे नृत्यान्ते याट्टपाते रटपटविभ्रे निर्मला मन्त्रमाला शुष्के कुक्षे वहन्ते। खरी खरी सखा चर्चनी प्रेतमाला। उच्चे शैत्याट्टहासे घरुघरुतरता त्वं चण्डमुण्डा प्रचण्डा। त्वं ब्राह्मी त्वं रौद्री त्वं च शुकगमना त्वं च देवी कुमारी। त्वं चक्रे चक्रहस्ता घरघरतरता त्वं वराहस्वरूपा। रौद्रे त्वं चर्ममुण्डा सकलभुवितले संस्थिते स्वर्गमार्गे। पाताले शैलशृङ्गे हरिहरिनमिते देवी चण्डे नमस्ते। रक्षत्वं मुण्डधारे गिरिगुहविहिरे निर्झरे पर्वते वा। संग्रामे शत्रुमध्ये शशिवरभविते संकटे कुत्सिते वा। व्याघ्रे चौरे च सर्वेभ्यो दधिभुवितले तथा वह्निमध्यदुर्गे। रक्षे त्वां दिव्यमूर्ति प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। इत्येवं बीजमन्त्रे स्तवनमितं शिवं पातकं व्याधिनाशं प्रत्यक्षं दिव्यरूपं ग्रहणमथनं मर्दनं शाकिनाकम्। इत्येवं वेगवेगं सकलभयहरं मन्त्रमूर्तिश्च नित्यं। मन्त्राणां स्तोत्रं यः पठति लभतो प्रार्थितां मन्त्रसिद्धं। प्रार्थिना मन्त्रसिद्धं। ॐ नमः इति। ॐ चं चामुण्डे रां ह्रीं ह्रूं चरममुण्डे शबनवनहिते भीषणे भीमवक्त्रे क्रां क्रीं क्रूं क्रोधमूर्तिभिः कृतस्तव मुखे रौद्रदंष्ट्राकराले। कं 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 कालरात्रे भ्रमसि जगदिदं भक्षयन्ति ग्रसन्ति। हुङ्कारोच्चारयन्ति प्रददुर्दुरितं चण्डमुण्डा प्रचण्डा। ह्रां ह्रीं ह्रूं रुद्रमूर्ते त्रिभुवननमिते पाशहस्ते त्रिनेत्रे। ह्रां ह्रीं ह्रूं रङ्गे रङ्गे किलिकिलितरते शूलहस्ते प्रचण्डे। लां लीं लुं लम्भजिह्वे हसति कहलका शुद्धघोराट्टहासे। कङ्काले कालरात्रे प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। घ्रां घ्रीं घ्रूं घोररूपे घगघगघरजिटिते रारवरावघोरे। निर्मासिं शुष्कजङ्घे पिबतु नवरसा धूम्रधूम्रायमाने। द्रां द्रीं द्रुं द्रावयन्ते सकलभुवि तथा यक्षगन्धर्वनागेः। क्षां क्षीं क्षुं क्षोभयन्ते प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। भ्रां ह्रीं ह्रूं चण्डवक्रे हरिहरनिमिते रुद्रमूर्तिश्च कीर्ति। चन्द्रादित्यौ च कर्णौ जटमुकुटशिरो वेष्टितां केतुमालां। स्त्रक्वासौ चोरगेन्द्रा शशिकिरणनिभा तारकोहारकण्ठे। सा देवी दिव्यमूर्ति प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। खं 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 गवस्ते वरकरणनिभे सूर्यकान्ति स्वतेजा। विद्युज्ज्वालावलीनां नवशतिमहा कृत्तिका दक्षिणेना। वामहस्ते कपालं वरविमलसुरा पूरितं धारयन्ते। देवी दिव्यमूर्ते प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। हुं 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 हुङ्काररात्रे पुरुषतमथनी धूम्रमारी कुमारी। ह्रां ह्रीं ह्रूं हत्तिशोरा खिलकिलिकला शब्द अट्टहासे। हां हां भू प्रभूते किलिकिलितमुखा कीलयन्ते ग्रसन्ते। हुङ्कारोच्चारयन्ते प्रदहत दुरितं चण्डमुण्डा प्रचण्डा। भृङ्गे काले कपालिनी परिजनसहिते चण्डचामुण्डनित्या। रौं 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 रौङ्कारनित्ये शशिकरधवले कालकूटे दुरन्ते। हुं हुं हुङ्कारिणी सुरगणनिमिते कालकाले विकारे। त्रैलोक्यं वश्यकारे। प्रदहत दुरितं चण्डमुण्डा प्रचण्डा। वन्दे चण्ड प्रचण्डा डमरुमणिमारनोष्टा चकारघण्टे नृत्यान्ते याट्टपाते रटपटविभ्रे निर्मला मन्त्रमाला। शुष्के कुक्षे वहन्ते खरि खरि सखा चर्चिनी प्रेतमाला। उच्चे शैत्याट्टहासे घरु घरु तरता त्वं चण्डमुण्डा प्रचण्डा। त्वं ब्राह्मी त्वं रौद्री त्वं च शुकगमना त्वं च देवी कुमारी। त्वं चक्रे चक्रहस्ता घर घर तरता त्वं वराहा स्वरूपा। रौद्रे त्वं चर्ममुण्डा सकलभुवितले संस्थिते स्वर्गमार्गे। पाताले शैलशृङ्गे हरिहरिनमिते देवी चण्डे नमस्ते। रक्षत्वं मुण्डधारे गिरिगुहविहिरे निर्झरे पर्वते वा। संग्रामे शत्रुमध्ये शशिवरभविते संकटे कुत्सिते वा। व्याघ्रे चौरे च सर्वेभ्यो दधिभुवितले तथा वह्निमध्यदुर्गे। रक्षे त्वां दिव्यमूर्ति प्रदहतु दुरितं चण्डमुण्डा प्रचण्डा। इत्येवं बीजमन्त्रे स्तवनमितं शिवं पातकं व्याधिनाशं प्रत्यक्षं दिव्यरूपं ग्रहणमथनं मर्दनं शाकिनाकम्। इत्येवं वेगवेगं सकलभयहरं मन्त्रमूर्तिश्च नित्यं। मन्त्राणां स्तोत्रं यः पठति लभतो प्रार्थितां मन्त्रसिद्धं। प्रार्थिना मन्त्रसिद्धं। ॐ नमः इति।